त्रिलोचनाय भसमाङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै लकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय महेश्वराय मन्दार पुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्जवृन्दा सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय व्रसध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवै नरलोचनाय तस्मै वकाराय य नमः शिवाय स्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय शिव पञ्चाक्षरमिदं पुण्यम् या पठे शिवसन्निधो शिवलोके मवाप्नोति शिवेन सह मोदते